ओमोस्कलितपादानां भूमिरेवावलम्बनम् त्वयि जाता परदानां त्वमेव चरणं शिवे शिवशक्त्यायुक्तो यति भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अधस्त्वाम् आराध्याम् हरिहर विरुञ्चादिभिरभिम् प्रणम्तुं स्तोतुं वा कथमकृत पुण्यः प्रभवतीम् तनीयां सुम्पांसुं तव चरणपङ्के रुगभवं विरुञ्चिः सञ्चिन्वन् विरचयति लोकान विकलम् वहत्येनं शौरिः कथमपि सहस्रेण शिरसाम् हरः संशुद्धैनम् भजति भजितो धूलनवितिम् अविद्यानाम् अन्तः स्थिमिरमिहिरम् द्वीपनगरीम् जटानां चैतन्यम् स्तपकमकरन्दश्रुतिझरीम् दरिद्राणां चिन्तामणिगुणम् निगाजन्मजलदौ निमग्नानां दमुष्ट्राम् मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरतो दैवतगणः त्वमेका नैवासीम् प्रकटितवराभीत्यविनया भयाद्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणमेव निपुणौ तव हि चरणमेव निपुणौ हरिस्त्वाम् आराध्यम् प्रणतजन सौभाग्यजननी पुरा नारी भूत्वा पुररिपुमभिक्षोभमनयत् स्वरोभित्वां नत्वा रतिलयनवैक्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्
धनुर्भौष्पं मौर्वीं मधुकरमयी पञ्चविशिकाः वसन्तः सामन्तो मलयमरुदायोधनः वसन्तः सामन्तो मलयमरुदायोधनः तहं तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ये लब्ध्वा जगदितमनङ्गो विजयते वनत्काञ्चीदामाम् करिकलपकुम्भस्तननतां परीक्षीणामध्ये परिणतसरश्चन्द्रवदनां धनुर्बाणां पाशौ शिनिमपि तथा नाकरदलैः अन्पाशौ श्रीमपि तथा नाकरतलैः पुरस्तादास्तां नः पुरमतिपुराहो पुरुषिकम् सुधासिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिव पर्यङ्गनिलयां भजन्ति त्वां धन्याः कतिजन चिदानन्दलहरीं महीं मूलाधारे कमपि मणिपूरे हुतवहम् स्थितं स्वाधिष्ठाने कृतिमरुतमाकाशमुपरि मनोभिभ्रूमध्ये सकलमपि विद्वा कुलपदम् सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधादारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमद्युष्टवलयां स्वमात्मानं कृत्वा स्वभिषि कुलकुण्डे कुहरिणीं